श्रीगणेश द्वादशनाम स्तोत्रम्। श्रीगणेशाय नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्। सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम् इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम् इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत् विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम् इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः। प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत्। विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः। प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत्। विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः। प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत्। विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः। प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो। विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत्। विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। गणानामधिपश्चण्डो गजवक्त्रस्त्रिलोचनः। प्रसन्नो भव मे नित्यं वरदातर्विनायकः। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः। लम्बोदरश्च विकटो विघ्ननाशो विनायकः। धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि गणेशस्य तु यः पठेत्। विद्यार्थी लभते विद्यां धनार्थी विपुलं धनम्। इष्टकामं तु कामार्थी धर्मार्थी मोक्षमक्षयम्। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। संग्रामे संकटे चैव विघ्नस्तस्य न जायते। श्रीमुद्गलपुराणोक्तं श्रीगणेश द्वादशनाम स्तोत्रं संपूर्णम्। प्रिय मित्रों, गणेश जी के यह 12 नाम बहुत ही प्रभावशाली हैं। विद्या प्राप्ति के लिए प्रातःकाल स्नान आदि से निवृत्त होकर विद्यार्थी यदि इनको पढ़ करके विद्यालय जाते हैं तो बहुत ही तीव्र बुद्धि हो जाती है, परीक्षा में अच्छे नंबर आते हैं। व्यापार में पाठ करने से व्यापार की वृद्धि होती है, घर में पाठ करने से सुख शांति आती है। नित्य आप इनके पाठ करें। बहुत ही सरल और छोटे छोटे श्लोक हैं। नित्य अपने बच्चों को यह श्लोक आप याद करा सकते हैं। यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें, शेयर करें, लाइक करें। मिलते हैं एक और वीडियो में। जय श्री राम।